समक्षे श्रीमद्भगवत महात्म्य मूलपाठपाण कौमी अहम प्राथयामी मोबेना श्रेष्ठा आचार्य करते अहम प्राथयामी मम, मम उपरी आशीर्वाद ददा ओं नमो भगवते वासुदेवाय आवम्बन पाठ प्रारंभ करोमि ॐ नमो भगवते वासुदेवाय नारद उवाच खेदयसे बाले अहो चिन्ता तुराकथम् श्रीकृष्णचरणां भोजम् स्मर दुखम गमिष्यति द्रौपदी च परित्राता येन कौरवकस्मला पालिता गोपसुंदर्यः सकृष्णः पापिनो गतः

कलौ तु केवला भक्तिर ब्रह्मसा युज्य कारिणी इति निश्चित्य विचित्र रूपः सद्रूपाम् स्वं ससरयः चिन्मूर्ति सुंदरीं कृष्ण वद्वान्जलिं त्वया पृष्टं किं करोमि इति चय कदा स्वाम तदा गपय कृष्णो मदभक्तान् पोषयेति च अंगीकृतं त्वयाय तद्वै प्रशन्नो भू दा मुक्तिं दासिं ददौ तुभ्यं ज्ञान वै राग्य का स्वेन रूपेण वैकुंठत्वं करोषि च भूमं भक्तविपोषाय छायारूपं त्वया कृतं मुक्तिं च सहकृत्वा गता भुवे कृतादि द्वआ परस्य अंतम महानन्देन संतिता कलाव मुक्ति चयम् प्राप्ता पाखंडा मयपि पीडिता तदज्ञया गता शीघ्रम्

वृद्ध जात सुत तव तथा चिंता मुंच तमुपा चिंतयाम्यह कलिना सदृश कोपि युगो नास्ते वरानने तस्मिन् स्वाम् स्थापयिष्यामि गे हे गे हे जने जने अन्यधर्मां तिरस्कृत्या पुरस्कृत्या महो सवान तदानां लोके लोकेत्वां न प्रवर्तये वदन विताशये जीवा भविष्य कला विह पापिनो गमेश निर्भय कृष्ण मंदर चित्ते वसे भक्ति सर्वदा प्रेम रूपिणी न ते पश्य की नाशम स्वप्ने न न नेतो निसाचो राक्षसो वासुरो पिवा भक्ति मनस्का स्पर्शन न प्रभुर्भव न तपोभिर्न वेद ना ज्ञाने न ज्ञना कर्मणा साध्यते भक्त्या प्रमाण तत्र गोपिका नृणाम जन्म सहसा भक्त जायते कलौ भक्ति कलौ भक्ति भक्त्या कृष्णः पुरः स्थितः भक्तिद्रोहकरायेच तेशीतं ते, ते जगत्रये दुर्वासा दुःखमपन्नः पुरा भक्त विनিন্দकः अलम प्रतैरलम तीर्थै रलम योगै रलम मखै अलम ज्ञान कथालापयेर्भक्तिरेकैव मुक्तिदा सूत उवाच इति नारदनिर्णीतं स्वमात्म्यं निशयसा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत् भक्ति उवाच अहो प्रीतिस्ते प्रीति मईनीशला न कदाचि मुंंचा चित्ते कृपालुना त्वया साधो ध्वंसिता क्षणात् पुत्रयोश्चेntनानास्ति ततो बोधय बोधय शूत उवाच तस्यावचह समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधन मारेभे कराग्रेण बिमर्तयन् मुखं संयोज्य कर्णाते शब्द मुच्च्चर ज्ञान प्रबोध्यता शीघ्र रे वैराग्य प्रबु्यता वेद वेदात गीता मुहुर्मुहु बोध्यम तदा कथञ्चिच्चोत्थितौ बलात् नेत्रैरनवलोकन्तौ जृम्भन्तौ शालशाबुभौ भगवत्पलितौ प्रायः शुष्ककाष्ठसमाङ्गकौ छुच्छामौ तौ निरीक्ष्यैव पुनः स्वाप परो जाता किं विधेयम् वयेति च अहो निद्रा कथं याति वृद्धत्वं च महत्तरम् चिन्तयन्निति स्मारयामाश भार्गव व्योमवाणी सदैवाभून् मारिषे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः एतदर्थम् तु सत्कर्म सुरऋषे त्वं समाचर तत्ते कर्मा विधास्यन्ते साधवा साधुभूषणाः सत्कर्मणि कृते तस्मिन् स निद्रा वृद्धतानयो गमिष्यति चडाद् भक्ति प्रसरिष्यति इत्याकाशवचः स्पष्टम् तत्सर्वैरपि विस्मृतम् नारदो विस्मयम् लेभे नेदम् ज्ञातमिति ब्रुवन् नारद उवाच अनयाकाशवाण्यापि गोपत्यत्वेन निरूपितम् किं वा तत्साधनं कार्यं येन कार्यं भवेत्तयो क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनम् मैया कि प्रकर्तव्यं यदुक्त व्योम भाषाया सूत उवाच तवि संस्थाप्य निर्गत नारदो मुनि तीर्थ तीर्थ विनम्य रक्षे मुनीस्रा वृत्ता सर्व किचि निश्चेनोच्य असाध्यं के प्रोचर दुर्गेयी चापरे मूखीभूता कियलायिता हाहाकारो महानासी त्रैलोके विस्म वहा वेदवेदान्तघोषैश्च बेदा गीतापाठेर्विबोधितं भक्तिज्ञानविरागाणां नोदतेष्ठतिकं यदा उपायो न परोस्तीति कर्णे कर्णे जपन् जनाः योगिना नारदेना पि स्वयं नो ज्ञायते तु यत् तत कथं सक्यते भक्तो मित्रै रिहमानुसैह एवम ऋषि कदैहि प्रष्टये नेडी युक्तं दुरासदं ततश्चिन्ता तुरह बदरेव नमागतः तपश्चरामि चात्रे ते तदर्थं कृतनिश्चया तावदर्श पुरतः मुनीश्वरान् कोटिसूर्यसमाभाषा वाच मुनि सत्तमा नारद उवाच इदानीं भूरी भाग्येन भवि संगमो भव ब्रुवतां ब्रुवता कृपां कृपा परि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पंचहायन संयुक्ता पूर्वी पूर्वजा सदा वैकुंठ निल हरिर्तन कथा लीलामृतरसोन्मत्ता कथात्रक हरि शरण ही नित्यम् येषां मुखे वचः अतः कालशमादेष्टा जरायुष्मान्न बाधते एषाम् भ्रूभङ्गमात्रेण द्वारपालौ हरे पुरा भूमौ निपतितौ सद्यौ यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यो मयि दीने दयापरै अशरीर गिरोक्तं यत् तत्किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रभुवन् सबस्तर भक्ति जानविराग सुख मुत्पते कथम स्थापन सर्वर्णेश प्रेम पूर्व प्रयत्न कुचुंता कुरते वर्षे हर्ष चित्ते सह उपायः सुखसाध्योऽत्र वर्तते पूर्व एव हि अहो नारद धन्योऽसि विरक्तानां शिरो मणिः सदा श्रीकृष्णदासाना अग्रगे अग्रणी योगभास्करः त्वयि चित्रं न मन्तव्यम् भक्त्यार्थ मनुवर घटते घटाते कृष्णदास सस्या भक्ते हिसन्ता सदा तिष्विर बहुलों के प्रकटे कृता श्रमशाथ्याश्चते सर्वे प्रायास्वर्ग फल प्रदा भय कुंठसाध कहाँ सतु गोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्ये न लभ्यते सत्कर्म तव निर्दिष्टं व्योम वाचा तदुच्यते सुरस्वाद्य स्थिरचित्तः प्रसन्नधीः द्रव्ययज्ञास्तपो यज्ञः योगय तथा परे स्वाध्याय ज्ञानय ते तो कर्म विषूचका सत्कर्म सूचको नून ज्ञानयृ तो श्रीमद्भागवतालाप सतुगीता सुखा दिवि भक्ति ज्ञान विराकाण तद महत् व्रज व्रजिष्यति द्वयो कष्ट सुखम भक्तिर्भविष्य प्रलय हि गमिष्यन्ति श्रीमद्भागवत कलेर दोषा इमे सर्वे कलेर्दोषाइ इव वा। ज्ञान वैराग्य संयुक्ता भक्ति रसावहा वहाेहम प्रतिजन ततः क्रीड़ा क्यों नारद उवाच वेद वेदात गीता पाठ ही प्रबोधित भक्ति ज्ञान विरागण नोदतिष्ठत्रिक यदा श्रीमदभागवतालापात्थ बोधमेश्य तत्कथा सुतो वेदार्थः श्लोके श्लोके पदे पदे छिन्दन्तु शं स्वयं भवन्तो मोघदर्शना विलम्बो नात्र कर्तव्या शरणागत वत्सला कुमारा ऊचुः वेदोपनिषदां सारा जाता भागवते कथा अत्युत्तम ततो भाति पृथक् भूता फलाकृति आ मूलाग्रम नास्ते न ना स्वाद्यते यथा स भूय सं भूतः

पृथक भूता चा मिष्टा तथा भागवती कथा इदम भागवतम नाम पुराण ब्रह्म संक्तिरा गण स्थापनाय प्रकाशित वेदात गीताया अपि कर्तरी फरीतापवती व्यासे मुयत सागरे तदा त्वया पुरा प्रो तदीय श्रवणा सद्यो निर्बोधो बादरायणः तत्र ते विस्मयः केन यतः प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं नारद नारदधृवाच यद्दर्शनं च विनिहन्त्यशुभानि सद्यः श्रेयस्तनोति भवदुखदवार्दितानाम् निःशेषशेषमुखगीत कथयेकपाना प्रेम प्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन् मसमर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोह मदान्धकार नाशं विधाय हितदो दायते विवेक नी हितदो दायते विवेक ओम श्री पद्मपुराणे उत्तरखंडे श्रीमदभागवत महात्म्ये कुमार नारद संवाद ओम नमो भगवते वासुदेवाय जय श्री राधे नारायण